ఓం శ్రీ మహాగణాధిపతయే నమః. ఓం శ్రీ గురుభ్యో నమః. హరి ఓం. శ్రీ ధన్వంతర్యష్టోత్తర శతనామ స్తోత్రం. ధన్వంతరిః సుధాపూర్ణకలసాఢ్యకరో హరిः జరామృతిత్రస్తదేవ ప్రార్థనా సాధకः ప్రభుः నిర్వికల్పో నిస్సమానో మందస్మితముఖాంబుజः ఆంజనేయప్రాపితాద్రిः పార్శ్వస్థవినతాసుతः నిమగ్నమందరధరः కూర్మరూపీ బృహత్తనుः నీలకుంచితకేశాन्तः పరమాద్భుతరూపధృత్ కటాక్షవీక్షణాస్వస్థవాసుకిः సింహవిక్రమः స్మర్తృహృద్రోగహరణో మహావిష్ణ్వంశసంభవः ప్రేక్షణీయోత్పలశ్యామా ఆయుర్వేదాధిదైవతం భేషజగ్రహణానేహः స్మరణీయపదాంబుజः నవయౌవనసంపన్నः కిరీటాన్వితమస్తకः నక్రకుండలసంశోభిశ్రవణద్వయసష్కులిः దీర్ఘపీవరదోర్దండः కంబుగ్రీవోంబుజేక్షణः చతుర్భుజः శంఖధరశ్చక్రహस्तो వరప్రదः సుధాపాత్రో పరిలసదామ్రపత్రలసత్కరः శతపద్యాढ్యహస్తశ్చ కస్తూరీతిలకాञ्చితः సుకపోలः సునాసశ్చ సుందరభ్రూలతాञ्చితः స్వంగులీతలశోభాढ్యో గూఢజత్రుర్మహాహనుः దివ్యాంగదలసద్బాహుः కేయూరపరిశోభితः విచిత్రరత్నఖచితవలయద్వయశోభితः సమోల్లసత్సుజాతాంసశ్చాంగులీయవిభూషితः సుధాగంధరసాస్వాదమిలద్భృంగమనోహరः లక్ష్మీసమర్పితోత్ఫుల్లకంజమాలాలసద్గలः లక్ష్మీశోభితవక్షస్కో వనమాలావిరాజితः నవరత్నమణిక్లుప్తహారశోభితకంధరः హీరనక్షత్రమాలాదిశోభారంజితదిङ्ముఖः విరజోంబరసంవీతో విశాలోరా పృతుస్రవాः నిమ్ననాభిः సూక్ష్మమధ్యः స్థూలజంఘో నిరంజనः సులక్షణపదాంగుష్టः సర్వసాముద్రికాన్వితः अलक्तकारक्तपादो मूर्तिमद्वार्तिपूजितः सुधाधान्योन्यसंयुध्यद्देवदैतेयसान्त्वनः कोटिमन्मथसङ्कासः सर्वावयवसुन्दरः अमृतास्वादनोद्युक्तदेवसङ्घपरिष्टुतः पुष्पवर्षणसंयुक्तगन्धर्वकुलसेवितः शङ्खतूर्यमृदङ्गादिसुवादित्राप्सरोवृतः विश्वक्सेनादियुक्पार्श्वः सनकादिमुनिस्तुतः साश्चर्यसस्मितचतुर्मुखनेत्रसमीक्षितः साशङ्कसम्भ्रमदितितनुवंस्यसमीडितः नमनोन्मुखदेवादिमौलिरत्नलसत्पदः दिव्यतेजः पुञ्जरूपः सर्वदेवहितोत्सुकः स्वनिर्गमक्षुब्धदुग्धवाराशिर्दुन्दुभिस्वनः गन्धर्वगीतापदानश्रवणोत्कमहामनाः निष्किञ्चनजनप्रीतो भवसम्प्राप्तरोगहृत् अन्तर्हितसुधापात्रो महात्मा मायिकाग्रणीः क्षणार्धमोहिनीरूपः सर्वस्त्रीशुभलक्षणः मदमत्ते भगमनः। सर्वलोकविमोहनः। स्रंसन्नीवीग्रन्थिबन्धासक्तदिव्यकराङ्गुलिः। रत्नदर्वीलसद्दस्तो देवदैत्यविभागकृत्। सङ्ख्यातदेवतान्यासो दैत्यदानववञ्चकः। देवामृतप्रदाता च परिवेशनहृष्टधीः। उन्मुखोन्मुखदैत्येन्द्रदन्तपङ्क्तिविभाजकः। पुष्पवत्सुविनिर्दिष्टराहुरक्षः शिरोहरः। राहुकेतुग्रहस्थानपश्चाद्गतिविधायकः। अमृतालाभनिर्विन्नयुध्यद्देवारिसूदनः। गरुत्मद्वाहनारूढः सर्वेशस्तोत्रसंयुतः। स्वस्याधिकारसन्तुष्टशक्रवह्न्यादिपूजितः। मोहिनीदर्शनायातस्थानुचित्तविमोहकः। शची स्वाहादिदिक्पालपत्नीमण्डलसन्नुतः। वेदान्तवेद्यमहिमा सर्वलोकैकरक्षकः। राजा राजप्रपूज्याङ्घ्रिः चिन्तितार्थप्रदायकः। धन्वन्तरेर्भगवतो नाम्नामष्टोत्तरं शतं। यः पठेत् सततं भक्त्या निरोगः सुखभाग् भवेत्। इति बृहद्ब्रह्मानन्दोपनिषदान्तर्गतं श्रीधन्वन्तर्यष्टोत्तरशतनामस्तोत्रम्।